रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः चतुर्दशः पाठः अनारिकायाः जिज्ञासा ऋकारान्त पुल्लिङ्गः बालिकायाः अनारिकायाः मनसि सर्वदा महती जिज्ञासा भवति, अतः सा बहून् प्रश्नान् पृच्छति। तस्याः प्रश्नैः सर्वेषां बुद्धिः चक्रवत् भ्रमति। प्रातः उत्थाय सा अन्वभवत् यत् तस्याः मनः प्रसन्नं नास्ति। मनोविनोदाय सा भ्रमितुं गृहात् बहिः अगच्छत्। भ्रमणकाले सा अपश्यत् यत् मार्गाः सुसज्जिताः सन्ति। सा चिन्तयति किमर्थं इयं सज्जा। सा अस्मरत् यत् अद्य तु मन्त्री आगमिष्यति। सः अत्र किमर्थम् आगमिष्यति इति विषये तस्याः जिज्ञासाः प्रारब्धाः। गृहम् आगत्य सा पितरम् अपृच्छत्। पितः मन्त्री किमर्थम् आगच्छति? पिता अवदत् पुत्री नद्याः उपरि नवीनः सेतु निर्मितः, तस्य उद्घाटनार्थं मन्त्री आगच्छति। अनारिका पुनः अपृच्छत् पितः किं मन्त्री सेतौ निर्माणम् अकरोत्? पिता अकथयत् नहि पुत्री, सेतोः निर्माणं कर्मकराः अकुर्वन्। पुनः अनारिकायाः प्रश्नः आसीत् यदि कर्मकराः सेतोः निर्माणम् अकुर्वन् तदा मन्त्री किमर्थम् आगच्छति? पिता अवदत् यतो हि सः अस्माकं देशस्य मन्त्री। पितः सेतोः निर्माणाय प्रस्तराणि कुतः आयान्ति? किं तानि मन्त्री ददाति? विरक्तभावेन पिता उदतरत् अनारिके प्रस्तराणि जनाः पर्वतेभ्यः आनयन्ति। पिता तर्हि किम् एतदर्थं मन्त्री धनं ददाति? तस्य पार्श्वे धनानि कुतः आगच्छन्ति? एतान् प्रश्नान् श्रुत्वा पिता अवदत् अरे प्रजाः धनं प्रयच्छन्ति। विस्मिता अनारिका पुनः अपृच्छत् पितः कर्मकराः पर्वतेभ्यः प्रस्तराणि आनयन्ति, ते एव सेतुं निर्मान्ति। प्रजाः धनं ददति, तथापि सेतोः उद्घाटनार्थं मन्त्री किमर्थम् आगच्छति? पिता अवदत् प्रथममेव अहम् अकथयम् यत् सः देशस्य मन्त्री अस्ति, सः जनप्रतिनिधिः अपि अस्ति। जनतायाः धनेन निर्मितस्य सेतोः उद्घाटनाय जनप्रतिनिधिः आमन्त्रित भवति। चल सज्जिता भूत्वा विद्यालयं चल। अनारिकायाः मनसि इतोपि बहवः प्रश्नाः सन्ति। शब्दार्थः महती बड़ी, जिज्ञासा जानने की इच्छा, अनुभवत अनुभव किया, मनोविनोदाय मन प्रसन्न करने के लिए, चिंतयति सोचती है, अस्मरत याद किया, सेतुः पुल, उदतरत अतरत उत्तर दिया, उदतरत उत्तर दिया, प्रस्तराणि पत्थर, सर्वकाराय सरकार के लिए, उद्घाटनार्थम उद्घाटन के लिए, निर्मान्ति निर्माण करते हैं बनाते हैं, ददति देते हैं। अभ्यासः मंत्री
निर्माणम, भ्रात्रा, कर्मकराह, जिज्ञासा, पित्रे, भ्रातृणाम, उद्घाटनार्थम, पितृभ्याम, नेतरी, अपृच्छत, चिंतयति।